शिवाय च शिवतराय च नमः वार्याय च वार्याय च नमः प्रतरणाय च तरणाय च नमः तीर्थाय च कुल्याय च नमः सख्याय च व्यञ्जाय च नमः शिखत्याय च प्रवैजाय च नमः त्रिगुणशीलाय च क्षयणाय च नमः कपर्दिने च पुरतये च नमः ईर्याय च प्रपद्याय च नमो व्रजाय च गोष्ठाय च नमः कल्प्याय च ज्ञेयाय च नमो निगत्याय च निवेद्याय च नमः काट्याय च गवरेठाय च नमः शुक्याय च हरित्याय च नमः वागुंसव्याय च रजस्याय च नमः लोप्याय च नमः उर्व्याय च सूर्व्याय च नमः वर्णाय च पर्णसदाय च नमः दूरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृभ्यो धनुष्कृभ्यो शवो नमो नमो वहाकिरिकेभ्यो देवानागुं हृदयेभ्यो विकीर्णत्वे नमो विचिन्वतेभ्यो नमो विक्षिणत्वेभ्यो नमः आनिरेहतेभ्यः द्रापे अन्धसत्पते दरिद्रनीललोहितः आसंप्रजनमेकं पशूनां मा विर्मारुं मोचनः किञ्चन ममत्त इमा रुद्राय तवसे कपर्दिने च वीराय प्रवरामहे मतिः यथा समसत्वे पदे चतुष्पदे विषं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजि शिवारुतस्य भेखजि परिणो रुद्रस्य हेतिर्विरक्तु तयानो निरजि वसे परिणो रुद्रस्य हेतिर्विरक्तु परित्वे खसतुर्मतिरगायोः अवशिरामवमद्रस्तनुखमीडस्तोकायतनयाय मेरुतमशिवतमशिवो नः सुमना भव परमे वृक्ष आरुदं निधाय कृतिं वसाना आचर पिनाकं विव्रदागै विकीर्दविरोहित नमते अस्तु भगवः जास्ते सहस्रगुं हेदयन्नमस्मन्निवपन्भूताः सहस्राणि सहस्रशो बहुवस्तवयेतयः तासामीशानो भगवः पराचीनामुखाकृति असङ्ख्याता सहस्राणि ये रुद्रा अधिभुञ्जम् ते कागुं सहस्रयोजने वदन्वा नितन्मसि अस्मिन् महत्तरुणव्यन्तरिक्षे भवादि ते कागुं सहस्रयोजने वदन्वा नितन्मसि नीलग्रीवाः शितिकण्ठा दिवगुं रुद्रा उपस्थिताः ते कागुं सहस्रयोजने वदन्वा नितन्मसि नीलग्रीवाः शितिकण्ठाः सर्वः अधः क्षमाचराः ते कागुं सहस्रयोजने वदन्वा नितन्मसि जे वृक्षेखु सपिञ्जरा नीलग्रीवा विरोहिता ते कागुं सहस्रयोजने वदन्वा नितन्मसि जे भूतानामधिपतयो वृश्चिका सह कपर्दिनः ते कागुं सहस्रयोजने वदन्वा नितन्मसि जे पदं पतिरक्षर ऐरविदा
आयुर्जुतः तेकागुं सहस्रयो जने वदन्वानि तन्मसि जे तीर्थानि प्रचरन्ति शिखाहतानि गङ्गिरः तेकागुं सहस्रयो जने वदन्वानि तन्मसि जेन्ये कुपिबन्ते पात्रे कुपिबतो जनन् एकागुं सहस्रयो जने वदन्वानि तन्मसि ज एतावन्तस भूयागुं ससदिशो रुद्राभितथिरे एकागुं सहस्रयो जने वदन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जे खम्बरे कमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो विरायन्तु ते जन्दिमोजसनो देशितमेकं वेदनः नमोऽस्तु रुद्रेभ्यो यन्तरिक्षे जे खम्बातैकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो विरायन्तु ते जन्दिग्मोजसनो द्वेष्टितमेकं वेदनः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खामन्नविकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो विरायन्तु ते जन्दिग्मोजसनो द्वेष्टितमेकं वेदनः हरिः ओम्।